श्री गुरुभ्यो नमः हरि ओम श्री परम गुरुभ्यो नमः हरि ओम श्रीमदानंद तीर्थ भगवत्पादाचार्येभ्यो नमः हरि ओम अथ श्रीमन्नारायणीयं दशकम 94 तत्वज्ञानोत्पत्ति प्रकार वर्णनम बंधमोक्ष स्वरूप वर्णनम भक्ति प्रार्थना वर्णनम च शुद्धा निष्काम धर्मैः प्रवर गुरुगिरा तत्स्वरूपं परं ते शुद्धं देहेन्द्रियादि व्यपगतमखिल व्याप्तमावेदयन्ते नानात्वस्थौल्यकार्ष्यादितु गुणज वपुः संगतोऽध्यासितं ते वह्निर्दारुः प्रभेदेष्विव महदनुता दीप्तता शान्ततादि आचार्याख्यादरस्थारणि समनुमिलच्छिष्यरूपोत्तराणि आवेदोद्भासितेन स्फुटतरपरिबोधाग्निना दह्यमाने कर्माली वासना तत्कृततनुभुवन भ्रान्तिकान्तारपूरे दाह्याभावेन विद्या सिघिनि च विरते त्वन्मयी खल्ववस्था एवं त्वत्प्राप्तितोऽन्यो न हि खलु निखिलक्लेशहानेरुपायः नैकान्तात्यन्तिकास्ते कृषिवदगद षड्गुण्यषट्कर्मयोगाः दुर्वैकल्यैरकल्य अपि निगमपथाः तत्फलान्यप्यवाप्ता मत्तास्त्वां विस्मरन्तः प्रसजिति पतने यान्त्यनन्तान् विषादान् त्वल्लोकादन्यलोकः क्वनु भयरहितो यत्परार्धद्वयान्ते त्वद्भीतः सत्यलोकेऽपि न सुखवसतिः पद्मभूः पद्मनाभ एवं भावे त्वद्धर्मार्जित भगुतमसां का कथा नारकाणां तन्मे त्वं छिन्दिबन्धं वरद कृपणबन्धो कृपापूरसिन्धो याथार्थ्यत्वन्मयैस्यैव हि मम न विभो वस्तुतो बन्धमोक्षौ माया विद्यातनुभ्यां तव तु विरचितौ स्वप्नबोधोपमौ तौ बद्धे जीवद्विमुक्तिं गतवती च विधा तावती तावदेकः भुङ्क्ते देहद्रुमस्थो विषयफलरसानापरो निर्व्यथात्मा जीवन्मुक्तत्वम् एवंविधम् इति वचसा किं फलं दूरदूरे तन्नामाशुद्धबुद्धेः न च लघुमनसः शोधनं भक्तितोऽन्यत् तन्मे विष्णोः कृषीष्टाः त्वयि कृतसकलप्रार्पणं भक्तिभारं येन स्याम् अंशु किञ्चित् गुरुवचनमिलत् त्वत्प्रबोधः त्वदात्मा शब्दब्रह्मण्यपीह प्रयतितमनसः त्वां न जानन्ति केचित् कष्टं वन्ध्यश्रमास्ते चिरतरमिगगां बिभ्रते निष्प्रसूतिं यस्यां विश्वाभिरामाः सकलमलहरा दिव्यलीलावताराः सच्चित्सान्द्रं च रूपं तव न निगदितं तां न वाचं भ्रियासम् यो यावान् यादृशो वा त्वमिति किमपि नैवावगच्छामि भूमन् नैवाञ्चानन्यभावक त्वदनुभजनमेवाद्रिये चैद्यवैरीन् त्वल्लिङ्गानां त्वदङ्घ्री प्रियजनसदसां दर्शनस्पर्शनादिः भूयान्मे त्वत्प्रपूजा नतिनुतिगुणकर्मानुकीर्त्यादरोऽपि यद्यल्लभ्येत तत्तत् तव समपहृतं देवदासोऽस्मि तेहं त्वद्देहोन्मार्जनाद्यं भवतु मम मुगुः कर्मनिर्मायमेव सूर्याग्निब्राह्मणात्मादिषु लसितचतुर्बाहुमाराधये त्वां त्वत्प्रेमार्द्रत्वरूपो मम सततम् अभिष्यन्दतां भक्तियोगः ऐक्यं ते दानहोम व्रतिनियमतपः साङ्ख्ययोगैर्दुरापं
त्वत्सङ्गेनैव गोप्यः किल सुहृतितमाः प्रापुरानन्दसान्द्रं भक्तेष्वन्येषु भूयः स्वपि भौमनुषे भक्तिमेव त्वमासां तन्मे त्वद्भक्तिमेव दृढय हरगदान् कृष्णवातालये स श्रीमन्नारायण अखिलगुरो भगवन्नमस्ते श्रीहरये नमः।